हरिः ओम्। एकदा सुखमासीनं शङ्करं लोकशङ्करं प्रपच्य पार्वती भक्त्या कर्पूरधवलं शुभम्। श्रीपार्वत्युवाच भगवान् देवदेवेश शम्भो शङ्कर शाश्वत महादेव जगन्नाथ शिव विश्वार्तिहारिका संग्रामे संकटे घोरे भूतप्रेताधिके भये दुःखदावाग्निसन्तापे बन्धने व्याधिसङ्कुले दारिद्र्ये महति प्राप्ते कुष्ठरोगे ज्वरे भ्रमे चातुर्धिके सन्निपाते वाते पित्ते कफे तथा शोकाकुलेषु मर्त्येषु केन रक्षा भवेद्ध्रुवम्। श्रीरुद्र उवाच शृणुदेवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा कवचं कपिनाथस्य वायुपुत्रस्य धीमतः तद्गुह्यं तं प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। उज्जदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। अस्य श्री हनुमत्कवचस्तोत्र महामन्त्रस्य श्रीरामचन्द्र ऋषिः वीर हनुमान् देवता अनुष्टुप् छन्दः। श्रीरामदूत प्रीत्यर्थे जपे विनियोगः ध्यानम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। स्फाटिभक्तां स्वर्णकान्ति द्विभुजं च कृताञ्जलिं कुण्डलद्वयं संशोभिमुखाम्भोजं हरिं भजे। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्।
हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणः सख पिङ्गाक्षो मितविक्रमा उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् विजयं लभिते सत्यं परं सौख्यमवाप्नुयात् भूतप्रेतपिशाचादि ब्रह्मराक्षसदर्शने सिंहव्याघ्रभये प्राप्ते शत्रुशास्त्रस्त्रपञ्जरे दुःखे महारणे चैव पिशाचग्रहपातके शतवारं पठेन् नित्यं मण्डलं भक्तितत्परः सर्वसौख्यमवाप्नोति त्रिसन्ध्यं रामपोषित अपराजितपिङ्गाक्ष नमस्ते रामपूजिता प्रस्थानां च करिष्यामि सिद्धिर्भवतु मे सदा आयुः प्रज्ञां यशो लक्ष्मीं श्रद्धां पुत्रा सुशीलतम् आरोग्यं देहि सौख्यं च कपिनाद नमोऽस्तु ते दीने मयि दयां कृत्वा मम दुःखनिवारय ऐश्वर्यं पुत्रलाभं च लक्ष्मीं देहि सदा प्रभो त्वत्पादपङ्कजद्वन्द्वं विना नान्यं भजाम्यहम् न्यूनातिरिक्तं यत्किञ्चित् तत्सर्वं क्षन्तुमर्हसि माता त्वं च पिता त्वं च गुरुस्त्वं च प्रभुर्मम त्वामेव शरणं प्राप्तं रक्ष मां करुणानिधे नानाविघ्नां च रोगां च नाशय त्वं सदा मम त्रिलक्षं हुमन्नाम यो जपेद्भक्तितत्परः राजद्वारे महाघोरे भयं चैवारि सङ्कटे ब्रह्मराक्षसभूतानां भयलेशो न विद्यते इति श्रीहनुमत्कवचं सम्पूर्णम्।